कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभं नासाग्रे वरमौक्तिकं करतले वेणुं करे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावलीर्गोपस्त्री परिवेष्टितो विजयते गोपालचूडामणिः फुल्लेन्दीवरकान्तिमिन्दुवदनं बरहवतं सप्रियं श्रीवत्सं कमुदारकौस्तुभधरं पीताम्बरं सुन्दरं गोपीनां नयनोत्पलार्चिततनुं गोपसङ्घावृतं गोविन्दं कलवेणुवादनपरं दिव्याङ्गभूषं भजे ॐ क्लीं देवः कामदेवः कामबीजशिरोमणिः श्रीगोपालको महीपालः सर्ववेदान्तपारगः धरणीपालको धन्यपुण्डरीकः सनातनः गोपतिर्भूपतिः शास्ता प्रहर्ता विश्वतोमुखः आदिकर्ता महाकर्ता महाकालः प्रतापवान् जगज्जीवो जगद्धाता जगद्भर्ता जगद्वसु मत्स्यो भीमः कुहभर्ता हर्ता वाराहमूर्तिमान् नारायणो हृषीकेशो गोविन्दो गरुडध्वजः गोकुलेन्द्रो महाचन्द्रः शर्वरीप्रियकारकः कमलामुखलोलाक्षः पुण्डरीकः शुभावः दुर्वासः कपिलो भौमः सिन्धुसागरसङ्गमः गोविन्दो गोपतिर्गोत्रः कलिन्दी प्रेमपूरकः गोपस्वामी गोकुलेन्द्रो गोवर्धनवरप्रदः नन्दादिगोकुलत्राता दाता दारिद्र्यभञ्जनः सर्वमङ्गलदाता च सर्वकामप्रदायकः आदिकर्ता महीभर्ता सर्वसागरसिन्धुज गजगामी गजोद्धारी कामी कामकलानिधि कलङ्करहितश्चन्द्रो बिम्बास्यो बिम्बसत्तमः मालाकार कृपाकार कोकिलास्वरभूषणः रामो नीलाम्बरो देवो हलिदुर्दाममर्दनः सहस्राक्षपुरीभेत्ता महामारी विनाशन शिवः शिवतमो भेत्ता बलारातिप्रपूजकः कुमारी वरदायी च वरेण्यो मीनकेतनः नरो नारायणो धीरो राधापतिरुदारधि श्रीपतिः श्रीनिधिः श्रीमान् मापतिः प्रतिराजः वृन्द
वृन्दापति कुलग्रामी धामी ब्रह्म सनातन रेवती रमणोरमाश्चञ्चलश्चारुलोचन रामायण शरीरोऽयं रामी राम श्रियः पते शर्वरः शर्वरी शर्वः सर्वत्र शुभदायकः राधा राधायितो राधिराधा चित्तप्रमोदकः राधारति सुखोपेतो राधा मोहनतत्परः राधा वशीकरो राधा हृदयं भोज षट्पद राधालिङ्गन सम्मोहो राधानर्तनकुकः राधा संजात संप्रीति राधा कामफलप्रदः वृन्दापति कोशनिधिर्लोकशोकविनाशकः चन्द्रापतिश्चन्द्रपतिश्चण्डकोदण्डभञ्जनः रामो दाशरथी रामो भृगुवंशसामुदवः आत्मा रामो जितक्रोधो मोहो मोहन्धभञ्जनः वृषभानुर्भवो भावकाश्यपिः करुणानिधिः कोलाहलो हलिहाली हेली हलधरप्रियः राधामुखाब्जमार्तन्दो भास्करो विरजो विधु विधिर्विधाता वरुणो वारुणी प्रियः रोहिणी है दयानन्दी वसुदेवात्मजो बलिः नीलाम्बरो रौहिणेयो जरासन्धवधूमलः नागो नवाम्भो विरुदो विरहावरदो बलिः गोपथो विजयी विद्वांशिपि विशुटः सनातनः परशुरामवः चोग्राही वरग्राही शृगालः दमघोषोपदेष्टा च रथग्राही सुदर्शनः वीरापत्नी शस्त्राता जराव्याधिविघातकः द्वारकावास तत्त्वष्णो हुताशनवरप्रदः यमुना वेगसंहारि नीलाम्बरधरः प्रभुः विभुः शरासनो धन्वी गणेशो गणनायकः लक्ष्मणो लक्षणो लक्ष्यो रक्षो वंशविनाशनः वामनो वामनीभूतो बलिचिद्विक्रमत्रयः यशोदानन्दनः कर्ता यमलार्जुनमुक्तिदः उलुखली महामानी दामबद्धाः वैषमि भक्तानुकारी भगवान् केशवो चलखारकः केशिहा मधुहा मोही वृषासुरविघातकः अहासुरविनाशी च पूतना मोक्षदायकः कुब्या विनोदी भगवान् कंसं मृत्युर्महामखी अश्वमेधो वाजपेयो गोमेधो नरमेधवन् कन्दर्पकोटिलावण्यश्चन्द्रकोटिसुशीतलः रविकोटिप्रतीकाशो वायुकोटिमहाबल ब्रह्मा ब्रह्मन्दकर्ता च
कमलावाञ्छितप्रदः कमली कमलाक्षश्च कमलामुखलोलुपः कमलाव्रतधारी च कमलाभः पुरन्दरः सौभाग्याधिकचित्तोऽयं महामायी महोत्कटः तारकारिः सुरत्राता मारीचक्षोभकारकः विश्वामित्रप्रियो दान्तो रामो राजीवलोचनः लङ्काधिपकुलध्वंसी विभीषणवरप्रदः सीतानन्दकरो रामो वीरो वारिधिबन्धनः खरदूषणसंहारी साकेतः पुरवासनः चन्द्रावलीपतिकूलः केशी कंसवधोमरः माधवी मधुहा माध्वी माध्वीको माधवो मधुः मुञ्जाटवी गहमानो धेनुकारिर्धरात्मजः वंशीवटविहारी च गोवर्धनवनाश्रयः तथा तालवनोद्देशी भाण्डैरवनशङ्खः त्रिनावर्तकथाकारी वृषभानुसुतापतिः राधाप्राणसमो राधावदनाब्जमधुव्रतः गोपीरञ्जनदैवैष्णो लीलाकमलपूजितः क्रीडाकमलसन्दोहो गोपिका प्रीतिरञ्जनः रञ्जको रञ्जनो रङ्गो रङ्गीरङ्गमहीरुहः कामः कमारिभक्तोऽयं पुराणपुरुषः कविः नारदो देवलो भीमो बालो बालमुखम्बुजः अम्बुजो ब्रह्मसाक्षी च योगी दत्तवरो मुनिः ऋषभः पर्वतो ग्रामो नदीपवनवल्लभः पद्मनाभः सुरज्येष्ठो ब्रह्मा रुद्रो हि भूषितः गणानां त्राणकर्ता च गणेशो ग्रहिलो ग्रही गणाश्रयो गणाध्यक्ष क्रोधीकृतजगत्त्रयः यादवेन्द्रो द्वारकेन्द्रो मथुरावल्लभो धुरी भ्रमरः कुन्तली कुन्ती सुतरक्षी महामखी यमुना वरदाता च कश्यपस्य वरप्रदः शङ्खचूडवधोत्तमो गोपीरक्षणतत्परः पाञ्चजन्यकरो रामी त्रिरामी वनजो जयः फाल्गुनः फाल्गुनसखो विराधवथकारकः रुक्मिणी प्राणनाथश्च सत्यभामा प्रियङ्करः कल्पवृक्षो महावृक्षो दानवृक्षो महाफलः अंकुशो भूसुरो भामो भामको भरमको हरिः सरलः शश्वतः वीरो यदुवंशी शिवात्मकः प्रद्युम्नबलकर्ता च प्रहर्ता दैत्यः प्रभुः महाधनो महावीरो वनमाला विभूषणः तुलसीदाम शोभाढ्यो जालन्धर विनाशनः
चन्द्रः सूर्यो मृक्कन्दश्च भास्करो विश्वपूजितः रविस्तमोहावह्निश्च वाड्दवो वाड्दवानलः दैत्यदर्पविनाशी च गरुडो गरुडाग्रजः गोपीनाथो महीनाथो वृन्दानाथो वरोधकः प्रपञ्ची पञ्चरूपश्च लतागुल्मश्च गोपतिः गङ्गा च यमुनारूपो गोदावेत्रवती तथा कावेरी नर्मदा तापी गण्डकी सरयुस्तथा राजसस्तामसः सत्त्वी सर्वङ्गी सर्वलोचनः सुधामयो मृत्तमयो योगिनी वल्लभः शिवः बुद्धो बुद्धिमतां श्रेष्ठो विष्णुर्जिष्णुः शचीपतिः वंशी वंशधरो लोको विलोको मोहनाशनः रवरावो रवुरावो बालो बालबलाहकः शिवो रुद्रो नलो नीलो लाङ्गुलीलाङ्गुलाश्रयः पारदः पावनो हंसो हंसारूर्धो जगत्पतिः मोहिनी मोहनो मायी महामायो महामखी वशो विशाखपिः कालः कलिदमनकारकः भाग्यप्रदो वीरो राजकक्षयकारकः कोमलो वारुणो राजा जलदो जलधारकः हारकः सर्वपापघ्नः परमेष्टिः पितामहः खड्गधारी कृपाकारी राधारमणसुन्दरः द्वादशारण्यसम्भोगी शेषनागफलालयः कामश्याम सुखः श्रीधः श्रीपतिः श्रीनिधिः कृतिः हरिर्हरो नरो नारो नरोत्तमा ईशुप्रियः गोपालो चित्तहर्ता च कर्ता संसारतारकः अधिदेवो महादेवो गौरी गुरुरनाश्रयः सधुर्मधुर्विधुर्धाता भराता क्रूरपरायणः हयरिवो वानरारिर्वनाश्रयः वनं वनी वनाध्यक्षो महाबन्धो महामुनिः शमन्तकमणिप्राजनो विजनो विघ्नविघातकः गोवर्धनो वर्धनीयो वर्धनी वर्धनप्रियः वर्धन्यो वर्धनो वर्धी वर्धिन्यः सुमुखप्रियः वर्धितो वद्धको वृद्धो वृन्दारकजनप्रियः गोपालरमणी भर्ता साम्बुकुष्ठविनाशनः रुक्मिणी हरनः प्रेम प्रेमी चन्द्रावलीपतिः श्रीकर्ता विश्वभर्ता च नारायण नरो बली
जगदीश्चैव दत्तात्रेयो महामुनि व्यासो नारायणो दिव्यो भव्यो भावुकधारकः श्वः श्रेयसं शिवं भद्रं भावुकं भविकं शुभम् शुभात्मकः शुभः शास्ता प्रशस्ता मेघनादः ब्रह्मण्यदेवो दीनानामुद्धारकरणक्षमः कृष्णः कमलपत्राक्षः कृष्णः कमललोचनः कृष्णः कामी सदा कृष्णः समस्तप्रियकारकः नन्दो नन्दी महानन्दी मादी मादनकः किली मिली हिली गिली गोली गोलो गोलालयी गुली गुगुली मारकी शक्खिवटः पिप्पलकः कृति म्लेच्छः कालहर्ता च यशोदायश एव च अच्युतः केशवो विष्णुर्हरिः सत्यो जनार्दनः हंसो नारायणो लीलो नीलो भक्तिपरायणः जानकी वल्लभो रामो विरामो विहनाशनः सहस्रं शूर्महाभानुर्वीरबाहुर्महोदधिः समुद्रोब्धिरकूपारः पारावारः सरित्पतिः गोकुलानन्दकारी च प्रतिज्ञा परिपालकः सदरामः कृपारामः महारामो धनुर्धरः पर्वतः पर्वताकारो गयो गेयो द्विजप्रियः कमलाश्वतरो रामो रामायण प्रवर्तकः द्यौर्दिवो दिवसो दिव्यो भव्यो भाविभयापहः पार्वती भाग्यसहितो भ्राता लक्ष्मी विलासवान् विलासी साहसी सर्वी गर्वी गर्वितलोचनः मुरारिर्लोकधर्मज्ञो जीवनो जीवनान्तकः यमो यमादिर्यमनो यामी यामविधायकः वसुलीपां सुलीपां सुपन्दुरर्जुनवल्लभः ललिता चन्द्रिका माली माली मालम्बुजाश्रयः अम्बुजाक्षो महायज्ञो दक्षश्चिन्तामणिप्रभुः मनिर्दिनमनिश्चैव केदारो बदरीशयः बदरिवना सम्प्रीतो व्यासः सत्यवती सुतः अमरारिनिहन्ता च सुधा सिन्धुर्विधुदयः चन्द्रो रविः शिवः शूली चक्री चैव गदाधरः श्रीकर्ता श्रीपतिः श्रीदशीदेवो देवकीसुतः श्रीपतिः पुण्डरीकाक्षः पद्मनाभो जगत्पतिः वासुदेवो प्रमेयात्मा केशवो गरुडध्वज
नारायणः परं धाम देवदेवो महेश्वरः चक्रपाणिः कलापूर्णो वेदवेद्यो दयानिधि भगवन् सर्वभूतेषु गोपालः सर्वपालक अनन्तो निर्गुणोऽनन्तो निर्विकल्पो निरञ्जन निराधारो निराकारो निराभासो निराश्रय पुरुषः प्रणवातीतो मुकुन्दः परमेश्वरः क्षणावनिः सार्वभौमो वैकुण्ठो भक्तवत्सलः विशुनदामोदरः कृष्णो माधवो मथुरापति देवकी गर्भासम्भूत यशोदावत्सलो हरिः शिवः सङ्कर्षणः शम्भुर्भूतनाथो दिवस्पतिः अव्ययः सर्वधर्मस्नो निर्मलो निरुपद्रवः निर्वाणनायको नित्यो निलजीमूतसन्निभः कालाक्षयश्च सर्वज्ञः कमलारूपतत्परः ऋषिकेशः पीतवासा वासुदेवप्रियात्मजः नन्दगोपकुमारार्यो नवनीताशनः प्रभुः पुराणपुरुषः श्रेष्ठः शङ्खपाणिः सुविक्रमः अनिरुद्धश्चक्ररथः शार्ङ्गपाणिश्चतुर्भुजः गदाधरः सुरार्तिघ्नो गोविन्दो नन्दकायुधः वृन्दावनचर शौरिर्वेणुवाद्यविशारदः त्रिनावर्तान्तको भीमसाहसो बहुविक्रमः शकटासुरसंहारी बकासुरविनाशनः धेनुकासुरसङ्घातः पूतनारिर्नृकेसरी पितामहो गुरुसाक्षी प्रत्यगात्मा सदाशिवः अप्रमेयः प्रभुः प्राज्ञो प्रतर्क्यः स्वप्नवर्धनः गण्यो मान्यो भवो भावो धीरः शान्तो जगद्गुरुः अन्तर्यामीश्वरो दिव्यो दैवज्ञो देवता गुरुः क्षीराब्धिशयनो धाता लक्ष्मीवं लक्ष्मणाग्रजः धात्रीपतिर्मेयात्मा चन्द्रशेखरपूजितः लोकसाक्षी जगच्चक्षुः पुण्यचारित्रकीर्तनः मन्मथसौन्दर्यो जगन्मोहनविग्रहः मन्दस्मिततमो गोपो गोपिका परिवेष्टितः फुल्लरविन्दनयनश्चानुरन्ध्रनिसूदनः इन्दीवरदलश्यामो बर्हिबर्हावतंसकः मुरलीनिनदाह्लादो दिव्यमालो वराश्रयः सुकपोलयुगः शुभ्रुयुगलः सुललाटकः कम्बुरीवो विशालाक्षो लक्ष्मीवान् शुभलक्षणः
वक्षाश्चतुर्बाहुश्चतुर्मूर्तिस्त्रिविक्रमः कलङ्करहितः शुद्धो दुष्टशत्रुनिबर्हणः किरीटकुण्डलधरः कटकाङ्गदमण्डितः मुद्रिकाभरणोपेतः कटिसूत्रविराजितः मञ्जीररञ्जितपदः सर्वाभरणभूषितः विन्यस्तपादयुगलो दिव्यमङ्गलविग्रहः गोपिकानयनानन्दः पूर्णश्चन्द्रनिभाननः समस्ता जगदानन्दसुन्दरो लोकनन्दनः यमुनातीरसञ्चारी राद्यामन्मथवैभवः गोपनारी प्रियो दान्तो गोपीवस्त्रापहारकः शृङ्गारमूर्ति श्रीधामातारको मूलकारणं सृष्टिसंरक्षणोपायः क्रूरासुरविभञ्जन नरकासुरहारी च मुरारिर्वैरिमर्दन आदितेयप्रियो दैत्यभीकरश्चेन्दुशेखरः जरासन्धकुलध्वंसी कंसारातिः सुविक्रमः पुण्यश्लोकः कीर्तनीयो यादवेन्द्रो जगन्नुतः रुक्मिणीरमण सत्यभामा जाम्बवती प्रियः मित्रविन्दानाग्नजिती लक्ष्मणः समुपासितः सुधाकरकुले जातोऽनन्तप्रबलविक्रमः सर्वसौभाग्यसम्पन्नो द्वारकायामुपस्थितः भद्रसूर्यसुतानाथो लीलामानुषविग्रहः सहस्रशोदशस्त्रीशो भोगमोक्षैकदायकः वेदान्तवेद्यः संवेद्यो वैधब्रह्मण्डनायकः गोवर्धनधरो नाथ सर्वैव दयापरः मूर्तिमान् सर्वभूतात्मार्तत्राणपरायणः सर्वज्ञः सर्वसुलभः सर्वशास्त्रविशारदः षड्गुणैश्वर्यसम्पन्नः पूर्णकामो धुरन्धरः महानुभावः कैवल्यदायको लोकनायकः आदिमध्यान्तरहितः शुद्धसात्विकविग्रहः आसमानसमस्तात्मा शरणागतवत्सलः उत्पत्तिस्थितिसंहारकारणं सर्वकारणं गम्भीरः सर्वभावन्यसच्चिदानन्दविग्रहः विश्वक्सेन सत्यसन्धः सत्यवान् सत्यविक्रमः सत्यव्रतः सत्यसंज्ञः सर्वधर्मपरायणः आपन्नार्तिप्रशमनो द्रौपदीमानरक्षकः
कन्दर्पजनकः प्राजनो जगन्नाटक वैभव भक्तवश्यो गुणातीतः सर्वैश्वर्यप्रदायकः दमघोषस्तद्वेषी बाणबाहुविखण्डन भक्तिप्रदो दिव्यः कौरवान्वयनाशनः कौन्तेयप्रियबन्धुश्च पार्थस्यन्दनसारथिः नारसिंहो महावीरस्तम्भजातो महाबलः प्रह्लादवरदः सत्यो देवपूज्यो भयङ्करः उपेन्द्रहीन्द्रावरजो वामनो बलिबन्धनः गजेन्द्रवरदः स्वामी सर्वदेव नमस्कृतः योगेश्वरेश्वर साक्षी क्षेत्रजन्यो ज्ञानदायकः योगिहितपङ्कजावासो योगमाया समन्वितः नादबिन्दुकलातीतश्चतुर्वर्गफालप्रदः सुषुम्नामार्गसञ्चारी सन्देहस्यान्तरसितः देहेन्द्रियमनः प्राणसाक्षी चेतः प्रसादकः सूक्ष्मः सर्वगतो देही ज्ञानदर्पणगोचरः तत्त्वत्रयात्मको व्यक्तः कुण्डली समुपाश्रितः ब्रह्मण्यः सर्वधर्मज्ञो शान्तो दान्तो गतक्लमः श्रीनिवासः सदानन्दी विश्वमूर्तिर्महाप्रभुः सहस्रशीर्षा पुरुषः सहस्रक्षः सहस्रपात् समस्तभुवनाधारः समस्तप्राणरक्षकः समस्तसर्वभावजयो गोपिका प्राणरक्षकः नित्योत्सवो नित्यसौख्यो नित्यश्रीर्नित्यमङ्गलः व्यूहार्चितो जगन्नाथः श्रीवैकुण्ठपुराधिपः पूर्णानन्द हनीभूतो गोपवेशधरो हरिः कलापकुसुमश्यामः कोमलः शान्तविग्रहः गोपङ्गनावृतोऽनन्तो वृन्दावनासमाश्रयः वेणुवादरतो श्रेष्ठो देवानां हितकारकः बालक्रीडासमासक्तो नवनीतस्य तस्करः गोपालकामिनीजारश्चोरजारशिखामणि परञ्ज्योतिः पराकाशः परावासः परिस्फुटः अष्टादशाक्षरो मन्त्रो व्यापको लोकपावनः सप्तकोटिमहामन्त्रशेखरो देवशेखरः विज्ञानजज्ञानसन्धानस्तेजोराशिर्जगत्पतिः भक्त
भक्तलोकप्रसन्नात्मा भक्तमन्दारविग्रह भक्तदारिद्र्यदमनो भक्तानां प्रीतिदायकः भक्ताधीनमनः पूज्यो भक्तलोकशिवङ्करः भक्ताभीष्टप्रदः सर्वभक्ताघौंहनिकृन्तनः अपार करुणा सिन्धुर्भगवान् भक्ततत्परः इति श्रीराधिकानाथ सहस्रं नाम कीर्तितम् स्मरणात् पापराशिनं खण्डनं मृत्युनाशनं वैष्णवानां प्रियकरं महारोगनिवारणं ब्रह्महत्यासुरापानं परस्त्रीगमनं तथा परद्रव्यापहरणं परवेशसमन्वितं मनसं वाचिकं कायं यत्पापं पापसम्भवम् सहस्रनामप्रर्थनात् सर्वं नश्यति तत्क्षणात् महादारिद्र्ययुक्तो यो वैष्णवो विष्णुभक्तिमान् कार्तिक्यं सम्पर्धेत् रात्रौ शतमष्टोत्तरक्रमात् पीताम्बरधरो धीमान् सुगन्धिपुष्पचन्दनैः पुस्तकं पूजयित्वा तु नैवेद्यादिभिरेव च राधाद्यानाङ्कितो धीरो वनमाला विभूषिता शतमष्टोत्तरं देवी परखे नाम सहस्रकम् चैत्रशुक्ले च कृष्णे च कुः संक्रान्तिवासरे पठितव्यं प्रयत्नेन त्रैलोक्यं मोहयेच्छनात् तुलसीमालया युक्तो वैष्णवो भक्तितत्परः रविवारे च शुक्रे च द्वादश्यां श्राद्धवासरे ब्राह्मणं पूजयित्वा च भोजयित्वा विधानतः पठेन्नाम सहस्रं च ततः सिद्धिः प्रजायते महानिशायं सततं वैष्णवो यः पठेत् सदा देशान्तरगता लक्ष्मी समायाति न संशयः त्रैलोक्ये च महादेवी सुन्दर्यः काममोहितः मुग्धः स्वयं समायन्ति वैष्णवं च भजन्ति ताः रोगी रोगात् प्रमुचेत बद्धो मुच्येत बन्धनात् गुर्विनी जनयेत् पुत्रं कन्या विन्दति सत्पतिम् राजानो वश्यतं यान्ति किं पुनः शूद्रमानवः सहस्रनामश्रवणात् पठनात् पूजनात् प्रिये धारणात् सर्वमाप्नोति वैष्णवो नात्र संशयः वंशीतटे चान्यवटे तथा पिप्पलकेऽथवा
कदम्बपादपटले गोपालमूर्तिसन्निधौ यः पठेद्वैष्णवो नित्यं स याति हरिमन्दिरम् कृष्णेनोक्तं राधिकायै मया प्रोक्तं पुरा शिवे नारदाय मया प्रोक्तं नारदेन प्रकाशितं मया त्वायिवरारोहे प्रोक्तमेतत् सुदुर्लभम् गोपनीयं प्रयत्नेन न प्रकाश्यं कथञ्चन षट्ठाय पापिने चैव लम्पटाय विशेषतः न दातव्यं न दातव्यं न दातव्यं कदाचन देयं शिष्याय शान्ताय विष्णुभक्तिरताय च गोदानब्रह्मयज्ञादेर्वाजपेयस्य च अश्वमेधसहस्रस्य फलं पार्थे भवेत् ध्रुवम् मोहनं स्तम्भनं चैव मारणोच्चाटनादिकम् यद्यवाञ्छति चित्तेन तत्तत् प्राप्नोति वैष्णवः एकादशं नरः स्नात्वा सुगन्धिद्रव्यतैलकैः आहारं ब्राह्मणे दत्त्वा दक्षिणं स्वर्णभूषणम् ततरम्भकर्तासौ सर्वं प्राप्नोति मानवः शतावृत्तं सहस्रं च यः पठेद्वैष्णवो जनः श्रीवृन्दावनचन्द्रस्य प्रसादात् सर्वमाप्नुयात् यद्गृहे पुस्तकं देवी पूजितं चैव तिष्ठति न मारी न च दुर्भिक्षं नोपसर्गभयं क्वचित् सर्पादिभूतयक्षाद्या नशन्ति नात्र संशयः श्रीगोपालो महादेवी वसेत् तस्य गृहे सदा गृहे यत्र सहस्रं च नाम्नां तिष्ठति पूजितम्।